श्रीविष्णुसहस्रनामस्तोत्रम् शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्माणशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कमर्चन्तः प्राप्नुयुर्मानवः शुभम्। को धर्म सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। त्वमेव चाचर्यन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन् नमस्यांश्च यजमानस्तमेव च। अनाधिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानांश्च मङ्गलम् दैवतं देवतानांश्च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषेर्नाम सहस्रस्य वेदव्यासो महामुनिः छिन्दो अनुष्टुप् तथा देवो भगवान् देवकीसुतः। अमृतांशोद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामाहृदयं तस्य शान्त्यर्थे विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अस्य श्रीविष्णुदिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् श्रीमहाविष्णुपरमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजं
देवकी नन्दनः स्रष्ठेति शक्तिः उद्भवक्षोभणो देव इति परमो मन्त्रः शशङ्खभृन्नन्दके चक्रेति कीलकम् शारङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे श्रीसहस्रनाम जपे विनियोगः ध्यानम् क्षीरोतन्वत्प्रदेशे शुचिमणिविलसत्सैकते मुक्तिकाणां माला क्लुप्तासनस्तस्फटिकमणिनिर्भैर्मुक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरतभ्रैरुपविरचितैर्मुक्तपीयूषवर्षैः आनन्देन पुण्यादरिनलिनगदा शङ्खपाणेर्मुकुन्दः भूपादो यस्य नाभिर्वयदसुरनिलश्चन्द्रसूर्योश्च नेत्रे कर्णावाशा शिरोद्धोर्मुखमपि दहनो यस्य वास्तेयमद्भिः अन्तस्तं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रम्यते त्वं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिरिज्ञानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम्। नमः समस्तभूतानाम् आदिभूताय भूद्भृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे शशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसेरुहेक्षणं सहारवक्षस्थलशोभितकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसेननं बुधश्याममायताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। नाम सहस्रप्रारम्भः। हरिः ॐ। विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्माश्च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोरक्षरेव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरेश्वरः
स्वयंभूर्शम्भुरादित्यः पुष्कराक्षो महास्वनः अनाधिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्टस्तविरो ध्रुवः अग्राह्य शाश्वतकृष्णो लोहिताक्षप्रदर्दनः प्रभुतस्त्रीककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अहं संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिदः सर्वादिरच्युतः वृषाकपरमेयात्मा सर्वयोगविनिस्मृतः वसुर्वसुमना सत्या समात्मा समितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिर्शुचिश्रवः अमृतः शाश्वतस्थाणुर्वरारोहो महातपः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदविद्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृदाकृतः चतुरात्मा चतुर्व्युवश्चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुः अमोघः शुचिर्ऊर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी विरहा माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाधृतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादधृत् महेश्वासो महीभर्ता श्रीनिवाससतां गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविन्दाम्पतिः मरीचेर्दमनो हंसः सुपर्णो भुजगौत्तमः हिरण्यनाभसुतपा पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहसन्दाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धामः सत्यसत्यपराक्रमः निमिषो निमिषस्वग्रीवाचस्पतिरुदारदिः अग्रणिग्रामिणि श्रीमान् न्यायो नेता समेरणः सहस्रमूर्ध्ना विश्वात्मा सहस्राक्ष सहस्रवात् आवर्तनो निवृत्तात्मा संवृतः संप्रदर्दनः अहं संवर्तको वहनिरनिलोधरणीधरः सुप्रसादप्रसन्नात्मा विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टशिष्टकृत्सुचिः सिद्धार्थसिद्धसङ्कल्पसिद्धिदसिद्धिसाधनः वृषा हि वृषभो विष्णु वृषपर्वः वृषोधरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजो धृतिधरः प्रकाशात्मा प्रतापनः
रुद्धो स्पष्टाक्षरो मन्त्रः चन्द्रांशुभास्करद्युतिः अमृतांशोद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतस्येतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पावनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृत्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तिरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्ठेष्ठ श्रीखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दो स्कन्दधरो धूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौर्यजनेश्वरः अनुकूलशतावर्तः पद्मे पद्मनिभेक्षणः पद्मनाभो अरविन्दाक्ष पद्मगर्भशरीरभृत् महर्तिरुद्धो रुद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षण्यलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवान् अमिताशनः उद्भवक्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्तानदो ध्रुवः परर्थी परमस्पष्टः तुष्टः पुष्टसुवेक्षणः रामो विरामो विरतो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः ऋतुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठे परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणुः प्रमाणं बीजमव्ययम् अनर्थोऽनर्थो महाकोशो महाभागो महाधनः अनिर्विण्णः स्तविष्टो भूर्धर्मयूपो महामकः नक्षत्रनेमि नक्षत्री क्षमक्षामः समीहनः यज्ञयुज्यो महेजश्च क्रतुसत्रां सतां गतिः सर्वदर्शि निवृत्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुवृतः सुमुखः सूक्ष्मः सुघोषः सुखुदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृद्धर्मे सदक्षरं सदक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गर्भस्तिनेमि सत्त्वस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतेर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपेन्द्रो भूरिदक्षिणः सोमपोऽमृतपः सोमः पुरुचित्पुरुषत्तमः विनयो जय सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः
अजो माहर्हस्वाभाव्योजिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मत्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत महावराहो गोविन्दः सुपेण कनकाङ्गदे गुह्यो गभीरो गहनो गुप्तचक्रगदाधरः वेदास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगहानन्दे वनमाली हलायुधः आदित्यो ज्योतिरादित्यसहिष्णुर्गतिसत्तमः सुदन्वाखण्डपरशुर्दारुणो द्रविणः प्रदः दिविक्स्पृक् सर्वदृग्व्यासो वाचस्पतिर्नियोजितः त्रिसामा सामगः सामः निर्वाणं भेषजं भिषक सन्न्यासं ऋक्षमशान्तो निष्ठा शान्तिपरायणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिर्वर्ते निवृत्तात्मा संक्षेप्ता क्षेमकृत् शिवः श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गसतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सङ्कीर्तिच्छिन्नसंशयः उदीर्णः सर्वतः चक्षुरनिशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्शोकः शोकनाशनः अर्चिस्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः कालनेमि निहाशौरिः शूरः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्ताकृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्म महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तवप्रियः स्तोत्रं स्तुतस्तोत्रारणः प्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तेरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गते सत्कृतिः सत्ता सद्भूति सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतवासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दूर्धरोधा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिर्शताननः एको नैकः सवः कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वरङ्गाश्चन्दनाङ्गदे वीरः विषमशून्यो धृताशीरश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषो धृतिधरः सर्वशस्त्रभृताम्बरः
प्रग्रहो निग्रहो व्याघ्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्युवश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगः सन्ततु सन्तु वर्धनः इन्द्रकर्म महाकर्म कृतकर्म कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनी शृङ्गे जयन्तः सर्वविच्चये सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारुद्धो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृतांशो अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुवृतः सिद्धः शत्रुजित् शत्रुतापनः न्याग्रोदोदुम्बरोश्वस्थः चाणूरान्ध्रनिषूदनः सहस्रार्ची सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तेरनघोचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कुशस्थूलो गुणभृन्निर्गुणो महान् अधृतः स्वधृतः स्वास्य प्राग्वंशो वंशवर्धनः भारकृत्कथितो योगे योगेशः सर्वकामदः आश्रमश्रमणक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितां दमः अपराजित् सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियार्होर्यः प्रियकृत्प्रीतिवर्धनः विहाय सद्गतिर्ज्योतिर्सुरुचिर्हुतभुग्विभुः रविर्विरचनो सूर्यः सवितारविलोचनः अनन्तहुतभुग्भोक्ता सुखदो नैकदोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डलीचक्रे विक्रम्योर्जितशासनः शब्दातिं शब्दसः शिशिरः सर्वरेकरः अक्रूरः पेशलो दक्षो दक्षिणक्षमिताम्बरः विद्वत्त्वमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणो सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्योर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनाधिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादि भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणधृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवः स्वस्तुरस्तारः सवितः प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभुग्यज्ञकृत् यज्ञे यज्ञभुग्यज्ञसाधनः यज्ञान्तु कृद्यज्ञगुह्यमन्नमन्नाद एव च आत्मयोनिर्स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितिशः पापनाशनः
शङ्खभृन्नन्दके चक्रे सारङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नम इति वनमाले गदे सारङ्गे शङ्खे चक्रे च नन्दके श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाले गदे सारङ्गे शङ्खे चक्रे च नन्दके श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाले गदे सारङ्गे शङ्खे चक्रे च नन्दके श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षत्व ॐ नम इति फलस्तुते श्लोकः इतेदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रदिव्याणां शेषेण परिकीर्तितं य इदं शृणुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्तको ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रं सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मान् अर्थार्थिश्चार्थमाप्नुयात् कामान् वाप्नुयात् कामे प्रजार्थिश्चाप्नुयात् प्रजः भक्तिमान्यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तये यशः प्राप्नोति विपुलं ज्ञाते प्राधान्यमेव च अचलां श्रेयमाप्नोति श्रेयप्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दते भवत्यारोगो धृतिमान् बलरूपगुणान्वितः रोगार्ते मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गण्यातितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा यान्ति ब्रह्म सनातनम् न वासुदेवभक्तानाम् अशुभं विन्दते क्वचित् जन्म मृत्युजराव्याधिर्भयं नैवोपजायते इमं स्तवमधीयानः श्रद्धा भक्तिः समन्वितः युज्येतात्मसुखः शान्तिः श्रीतुतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे ध्योसचन्द्रार्कनक्षत्राखं दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विद्रुतानि महात्मनः ससुरासुरगन्धर्वं स यक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजोबलं धृतिः वासुदेवात्मकन्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वगमनमाचारः प्रथमं परिकल्पितः आचारप्रथमो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवः महाभूतानि धातवः जङ्गमाजङ्गमंश्चेदं जगन्नारायणोद्भवम् योगज्ञानं तथा साङ्ख्यं विद्याशिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यकेशः त्रिन्लोकान् वाप्य भूतात्मा भुङ्क्ते विश्वभुग्व्ययः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं
पठेदिच्छेत पुरुषं श्रेयप्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ नम इति। अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तमं भक्तानामनुरक्तानां त्राता भव जनार्दन। श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छन्ति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशय ॐ नम इति। व्यास उवाच वासनाद्वासुदेवस्य वासितं ते जगत्त्रयम् सर्वभूतनिवासोऽस्ति वासुदेव नमोऽस्तु ते श्रीवासुदेव नमोऽस्तु ते ॐ नम इति। पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो। ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम नाम वरानन ॐ नम इति। ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। सहस्रकोटियुगधारिणे ॐ नम इति। संजय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्ममः। श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। आर्ता विषण्णा स्थितिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखा सुखिनो भवन्ति। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत्तत् सकलं परस्मै नारायणायेति समर्पयामि। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत्तत् सकलं परस्मै नारायणायेति समर्पयामि। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत्तत् सकलं परस्मै नारायणायेति समर्पयामि। जय श्री कृष्ण चैतन्य
प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। इति श्री महाभारते शतसहस्रिकायां संहितायां वैयासक्यामानुशासनिकपर्वणि श्री भीष्मयुधिष्ठिर संवादे श्री विष्णु सहस्रनाम स्तोत्रम संपूर्णम्। You are listening to Vrindavan Melodies. Please like and share our video and subscribe to our channel.